अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। दिल्ली विधानसभा निर्वाचनम् उद्दिश्य भाजपादलेन 29 प्रत्याशिनां नाम समन्विता स्वीया द्वितीया सूचिः प्रकाशिता। कपिलमिश्रः हरीश खुराना प्राप्तवन्तौ निर्वाचनोत्तरदायित्वं। तावत् 12 प्रत्याशिनां नाम्नां घोषणा प्रतीक्षमाणा। देशे अद्य आचर्यते राष्ट्रीय युव दिवसः। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्यां विकसित भारत युव नेत्री संवादे युवभिः समं कुर्यात् संवादम्। कन्नौज रेल स्थानके निर्माणाधीने यन्त्रसमस्या कारणेन तत्र भवनं छदिः पतिता। 28 श्रमिकाः परित्राताः। दुर्घटनायाः भविष्यति उच्चस्तरीयान्वीक्षणम्। लॉस एंजेलिस इति स्थलस्य अरण्येषु अग्निकाण्डदुर्घटना प्रतिदिनं नवे क्षेत्रे प्रसरति। अग्निकाण्डे एतस्मिन् $150 अर्बुद इति मुद्रायाः सम्पत्तिक्षतेः अनुमानम्। क्रीडावार्तायाम् इंग्लैंड दलं विरुध्य 5 स्पर्धायुतायै 20-20 श्रृङ्खलायै भारतीयदलस्य घोषणा। मोहम्मद शमी इत्येषः प्राप्तवान् स्थानम्। जनवरी मासस्य 22 दिनाङ्के आयोजयिष्यते प्रथमा स्पर्धा। इदानीं वार्ताः विस्तरेण। दिल्ली विधानसभा निर्वाचनम् उद्दिश्य भाजपादलेन स्वीया द्वितीया सूचिः प्रकाशिता। अत्र भारतीय जनता पार्टी इति दलस्य 29 प्रत्याशिनां नामानि समाहितानि सन्ति। तावत् एतस्यां सूचौ 5 महिला प्रत्याशिनः अपि सन्ति। सूच्यनुगुणं करावल नगरतः कपिलमिश्रः, शकूर बस्तीतः कर्नैल सिंहः, मटिया महलतः दीप्ति इंदौरा निर्वाचनं स्पर्धिष्यन्ते। तत्रैव कोण्डलीतः प्रियंका गौतमः, हरीश खुराना मोती नगर विधानसभासनाय स्पर्धिष्येते। ध्येयमिदं यत् भारतीय जनता पार्टी इति दलस्य केन्द्रीय निर्वाचन समितेः उपवेशनं भाजपा इति दलस्य अध्यक्षस्य जेपी नड्डा इत्येतस्य अध्यक्षतायां जनवरी मासस्य 10 दिनाङ्के समाचरिता आसीत्। अत्र उपस्थिताः केन्द्रीय निर्वाचन समितेः सदस्याः दिल्ली विधानसभा निर्वाचनाय निजदलस्य द्वितीय सूचौ 29 प्रत्याशिनां नामभ्यः स्वीय स्वीकृतिं प्रदत्तवन्तः आसन्। विधानसभा निर्वाचने प्राप्तायाः सफलतायाः अनन्तरं भाजपा इति दलं महाराष्ट्रे स्थिते शिरडी इत्यत्र अद्य स्वामी विवेकानन्दस्य जयन्तीमुपलक्ष्य स्वीयं राज्याधिवेशनम् आयोजयेत्। कार्यकारिण्युपवेशने अत्र केन्द्रीय गृहमन्त्री अमित शाहः, राष्ट्रीय अध्यक्षः जेपी नड्डा, केन्द्रीय मन्त्री नितिन गडकरीः, पीयूष गोयलः अथ राज्यस्य अनेके मन्त्रिणः वरिष्ठाः नेतारः उपस्थिताः भवेयुः। एतस्मिन् अधिवेशने महाराष्ट्रस्य 10,000-अधिकं भाजपा इति दलस्य पदाधिकारिणः कार्यकर्तारः अपि सम्मिलिताः भवेयुः। अत्रान्तरे देवेन्द्र फडणवीस इत्येतस्य राज्यस्य मुख्यमन्त्रित्वेन शपथग्रहणानन्तरं भव्यम् अभिनन्दनमपि समाचरितं स्यात्। तत्रैव अधिवेशने अत्र स्वामी विवेकानन्दस्य विचारैः युवानः यथा आकर्षिताः भवेयुः तदर्थम् एकं विशेषाभियानमपि सञ्चालयिष्यते। केन्द्रीय गृहसहकारिता मन्त्री अमित शाहः अद्य महाराष्ट्रयात्रायै गच्छेत्। तावत् अमित शाहः तत्र शिरडी स्थले आयोज्यमानस्य महाराष्ट्र भाजपा प्रदेशाधिवेशनस्य समापनसमारोहे सम्मिलितः भवेत्। सममेव केन्द्रीयमन्त्री अमित शाहः तत्र शनि शिंगणापुर मन्दिरे अथ शिरडी साईबाबा इति मन्दिरे अपि दर्शनं पूजनं समाचरेत्। अद्य स्वामी विवेकानन्दस्य जन्मजयन्ती अस्ति।
स्वामी विवेकानन्दस्य विचारैः सदैव युवानः प्रेरिताः जाताः। जनवरी मासस्य 12 दिनाङ्के प्रतिवर्षं स्वामिनः विवेकानन्दस्य जयन्तीमुपलक्ष्य राष्ट्रिययुवदिवसः आचर्यते। तावत् अत्रावसरे अद्य प्रधानमन्त्री नरेन्द्रमोदी राजधान्यां दिल्ल्याम् आयोज्यमाने विकसित भारत युव नेतृसंवाद कार्यक्रमे युवभिः समं संवादं कुर्यात्। भारतमण्डपम् इति स्थले आयोज्यमाने एतस्मिन् कार्यक्रमे विशेष प्रदर्शनी अपि प्रदर्शयिष्यते। एतस्य कार्यक्रमस्य उद्देश्यं स्वामी विवेकानन्दस्य विचाराणां कार्याणां च यूनां मध्ये प्रापणम् अस्ति। तावत् ऐषमः राष्ट्रीय युवा दिवसस्य केंद्रीय विषयः अस्ति युवा एक स्थायी भविष्य के लिए लचीलेपन और जिम्मेदारी के साथ राष्ट्र को आकार देना इति युवा स्थायी भविष्यार्थम् उत्तरदायित्वेन सह राष्ट्राय प्रारूप प्रदानम् इति। अग्रे वर्धामहे उत्तरप्रदेशस्य कन्नौज रेलस्थानके महती दुर्घटना सञ्जाता। रेलस्थानके तत्र निर्माणाधीने तत्र भवने दुरापन्नेन यन्त्रसमस्या कारणेन छदिः पतिता। एतेन अनेके श्रमिकाः तत्र व्रणिताः जाताः। कानपुरस्य अधिकारिणः के विजयेन्द्र पाण्डियन् इत्येतस्य अनुसारं प्रायः 28 श्रमिकाः तत्र परित्राताः जाताः, अथ 6 श्रमिकाः गम्भीररूपेण तत्र व्रणिताः सन्ति। श्रमिकान् स्थानीय प्रशासनस्य सहयोगेन रेलभागस्य अधिकारिभिः कर्मचारिभिः च चिकित्सालयं प्रापितवन्तः। एतस्याः दुर्घटनायाः अन्वीक्षणार्थं 4 अधिकारिणां समितिः संघटितं गता। तावत् दुर्घटनायां व्रणितेभ्यः श्रमिकेभ्यः रेलविभागपक्षतः आर्थिकसहायता अपि प्रदीयमाना अस्ति। ये सारे मेरे मजदूर, सारे लेबर मेरे साथ के इसमें करीब 20-25 लोग थे और एक बाबूजी भी थे, वो भी उसके ऊपर ही थे शायद। और नीचे भी बहुत कुछ लोग थे, नीचे भी जो पिलर को ये इसको लगा रहे थे, शटरिंग को डीलिंग कर रहे थे। साम्प्रतं महाकुंभ संबद्धा वार्ता। प्रयागराजे श्वः महाकुंभः समारभते। महाकुंभस्य समारम्भः पौषपूर्णिमायां प्रथमामृतस्नानेन समं भविष्यति। एतस्मै भव्य आयोजनाय तत्र सर्वाः सज्जताः सम्पूरितं गताः। तत्र 12 वर्षाणाम् अनन्तरं महाकुंभस्य आयोजनं विधीयमानम् अस्ति। महाकुंभे सहभागितार्थं जूना अखाड़ा इत्येतस्य आचार्य महामण्डलेश्वरः स्वामी अवधेशानन्दगिरी महाराज वर्यः ऐषमः महाकुंभाय विहिताः विशेषसज्जताः आलक्ष्य प्रधानमन्त्रिणे नरेन्द्रमोदी इत्येतस्मै अथ मुख्यमन्त्रिणे योगी आदित्यनाथाय धन्यवादं प्रदत्तवान्। अवधेशानन्दगिरी महाराज वर्यः उक्तवान् यत् प्रधानमन्त्रिणः मोदिनः सत्यसङ्कल्पेनैव प्रयागराजे उत्तमव्यवस्थाः सञ्जाताः सन्ति। सहैव स्वामिना अवधेशानन्दवर्येण मुख्यमन्त्री योगी आदित्यनाथः कुशलः प्रशासकः प्रतिपादितवान्। ध्येयमिदं यत् जूना अखाड़ा इति समूहः भारते नागा साधूनां पुरातनः बृहत्तमः च एकः समूहः अस्ति। सरकार की व्यवस्था उत्तम कोटि की है। मैं तो ये भी कहना चाहूँगा कि माननीय योगी जी ने एक अद्भुत प्रबंध किया है। वो एक कुशल प्रशासक हैं, अद्भुत शासक हैं, एक विचित्र उपासक हैं। बहुत बहुत बधाई। माननीय प्रधानमंत्री जी के सत्संकल्प से यहाँ एक विचित्र व्यवस्थाएं दिखाई दे रही हैं जो अत्यंत मोहक हैं, सबको प्रियकर और रुचिकर सुखकर लग रही हैं। तावत् संयुक्त राज्य अमेरिकायाः लॉस एंजेलिस इति स्थलस्य अरण्येषु अग्निकाण्ड दुर्घटना प्रतिदिनं नवे क्षेत्रे प्रसरति। एतस्मिन् अग्निकाण्डे $150 अर्बुद इति मुद्रायाः सम्पत्तिक्षतेः अनुमानम् अस्ति। क्रीडावार्तायाम् इंग्लैंड दलं विरुध्य 5 स्पर्धायुतायै 20-20 श्रृङ्खलायै भारतीय दलस्य घोषणा सञ्जाता।
अत्र मुहम्मद शमी इत्येषः 14 मासानन्तरं स्थानं प्राप्तवान्। जनवरी मासस्य 22 दिनाङ्के आयोजयिष्यते शृङ्खलायाः प्रथमा स्पर्धा। एतस्मै स्पर्धायै तत्र सूर्यकुमार यादवः दलस्य नायकत्वं सम्भजिष्यते। तत्रैव अक्षर पटेलः उपनायकः दलस्य उपनायकत्वं सम्भालयिष्यति। प्रियवीक्षकाः, वार्तावली कार्यक्रमस्य प्रसारणं भवन्तः अद्य 7:30 द्रष्टुं शक्नुवन्ति। अवश्यम् अवलोकयन्तु। इदानीम् अधुना अल्पविरामयतद्वार्ता संस्करणं सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।